देवी कवच अर्गला कीलक यथा संख्याया पाठकर्मणि तत्पूर्वांगत्वेन श्री गोल्लदेव दरबारस्य पक्वान्नं भोग निर्माण कार्यकर्मणि तथा च तन्निमित्तकं प्रत्यक्ष देव श्री सूर्याय देव पूजस्यं पूजायां सामग्री सम्प्रोक्तौ प्राणाय विधाय नमः, पुंडरीकाक्षाय नमः, विष्णवे नमः, विष्णवे नमः, विष्णवे नमः। ए फूल बे भगवान सूर्य हाथ जोड़ूं छुं। ओम अरुणोरुण पंकजे विस्मलरुमले भीतिवरै करदानं सर्वचाहितमण्डलं त्रिनेत्रा कुलोव्रतानं ध्यानं समर्पयामि नमः। अक्षते आवाहनं, भगवान सूर्य को अक्षत चढ़ाने हैं। अक्षते आवाहनं समर्पयामि नमः। पाद्यार्थे जलम, एक चम्मच जल चढ़ाना है इसमें से, तो चम्मच पाद्यार्थे जलं समर्पयामि नमः। अर्घ्यम पाद्यार्थे जलं समर्पयामि नमः। अर्घ्यम सब हाल गया, सब आप एक ही परिवार तो है ये। पाद्यार्थे जलम ओम ऐश्वर्यम सहस्राशो तेजो राशै समर्पयामि नमः। श्री सूर्यदेवताय नमः अक्षता समर्पयामि नमः। श्री सूर्यदेवताय नमः पुष्पम समर्पयामि नमः। भगवान सूर्य को ये फूल लेकर के हाथ जोड़ेंगे। ओम आकर्षणैनौ रजसा वर्तमानो निवेशयन् मृत्यं मृत्यं च हिरण्यं सविता रथैनां देवो याति भुवनानि पश्यन्। श्री सूर्याय ध्यानं समर्पयामि नमः। छंदः, अपने हाथ में जल लेना है। छंदः ओम मेर पृष्ठ ऋषि स्वतलं छंदः कुर्मो देवता आसनोपवेशे विनियोगः। छोड़ दीजिए, पिंड है छोड़ो छु पृथ्वी तो तो फांसी लाग रहे पृथ्वी तो। ओम पृथिव्यै नमः, ओम कमलासनाय नमः इत्यासनं संपूज्य पुनरर्घं संस्थाप्य। इसमें अक्षत ठाकुर फिर जाना है। पुनरर्घं संस्थाप्य समस्त गंगे यमुने चैव गोदावरी सरस्वती नर्मदे सिंधु कावेरी जले अस्मिन् सन्निधं कुरु। गन्धौ जलौ जप पत्र पुष्प अक्षदादि तृष्णिं निष्प्रेक्षौ तैन्दलेनाम् आत्मानं सम्प्रोक्षः करिष्यमाणः श्री गोलदेवता सन्निधौ ब्राह्मण द्वारा देवी कवच अर्गला कीलक यथा संख्याया पाठकर्मणि तत्पूर्वांगत्वेन ब्राह्मणस्य वर्ण सामग्री सम्प्रोक्ष प्राणाय विधाय नमः, पुंडरीकाक्षाय नमः, विष्णवे नमः।